मा सुपर्णोऽसि कर्तुमाश्रिभृते गिरोगायत्राञ्चक्षुर्बृहद्रथान्तरे पक्षौ स्तोम आत्मा छन्दाकुशङ्गानि यजो भुङ्खि नाम तामसे तनुर्वामदेव्यं यज्ञायज्ञियं पुष्णदस्याः सभाः सुपर्णोऽसि गरग्मान् दिवं गच्छत स्वः पत घंटस्थकरुणाय नमः सर्वोपचारार्थे गन्धाक्षतपुष्पाणि समर्पयामि करुणमुद्रां प्रदर्श्य सर्वोपचारार्थे गन्धाक्षतपत्रपुष्पाणि समर्पयामि ततः हस्ते अक्षतान् पुष्पाण्यादाय करौषपुटीकृत्य आधारशक्त्यै नमः वसुन्धरायै नमः ध्यानम् ओम मास्योना पृथिवीनो भवानि क्षरानि वेधनि दक्षानः सर्वसप्रथाः आधारशक्त्यै नमः कूर्मासनाय नमः विलासनाय नमः सुखासनायै नमः ध्यानपुष्पाणि समर्पयामि सर्वोपचारार्थे गन्धाक्षतपत्रपुष्पाणि समर्पयामि।